नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्वती आदौ प्रमुखाः वार्ताः। श्रीनारायण गुरुदेवः सनातनधर्मवक्ता नास्ति इति मुख्यमन्त्री पिणराई विजयन्। गुरुवरं धर्मसन्न्यासिवर्यमिति परिवर्तयितुं यत्नः। विवादपरामर्शः शिवगिरि तीर्थाटनवेलायाः उद्घाटनवेदिकायां। पिणराई विजयनस्य वाणीं प्रतिरुध्य वेल्लापल्ली। पार्टिपक्षं विरुध्य प्रस्तावं कृत्वा जी सुधाकरन्। मौनेन उपविष्टुं कालोऽयं प्रभुजनानां नास्ति इति च जी सुधाकरन् अवदत्। समये एव सीपीएम पत्तनतिट्टा जनपदस्थमेलने प्रवृत्ता विमर्शकार्याणि सुधाकरम् आक्षेपयितुमासीत् इति च सुधाकरः अवदत्। कण्णूर जनपदे हत्यापराधेः गृहप्रवेशकार्याय अतिथिवत् सीपीएम नेतारः तथा सीपीएम दलस्य दुर्वृत्ताः च। जयराजस्य सान्निध्यं वडकुम्बाडे निखिल वध घटनायां मुख्य अपराधी श्रीजितस्य गृहप्रवेशनकार्ये आसीत्। अन्य अतिथयः टीपी वधस्य अपराधी मोहम्मद शाफी, शुहैब वधे अपराधकः आकाश तिल्लंगेरी च आस्ताम्। तिरुवनन्तपुरस्थ करकुलस्थ पीए असीस् कलालयस्य अन्तः भस्मीकृत मृतदेहः कलालयस्वामिनः देहं वा इति सन्देहः। नूतनतायाः निर्मित निवासरचनायामासीत् मृतदेहः। कल्लूर क्रीडास्थाने आपद्घटनायां जनत्रयं न्यायबन्धने। वृणितजनप्रतिनिधि एमएलए उमा तोमस् वर्यायाः स्वास्थ्यकार्ये प्रगतिः। समये एव चलनचित्रकलाकाराणाम् उपरि प्रश्नकरणं सञ्जातं। सिजोई वर्गीसं दिव्या उण्णिं च एतदनु प्रश्नं करिष्यतः। समये एव नृत्यसङ्घाटकान् आनुकूलतां कृत्वा मन्त्री सजी चेरियान्। सुरक्षाकार्ये प्रवृत्त अपजयकार्यं गणय्य संयुक्तपक्षात् च परिशोधनसमितेः प्रत्यावेदनपत्रिका बहिरागता। कट्टप्पनस्थाने आत्माहुतिं कृत निक्षेपकम् आक्षेपं कृत्वा एम्एम् मणि। साभवे मानसिक समस्या आसीत् वा इति परिशोधना करणीया इति एम्एम् मणि अवदत्। समये एव उचितरीत्या मृत्युदायित्वात् मार्गवक्रं कृत्वा तथा दलनेतारं परिरक्षणं कृत्वा च मणेः विलक्षणं प्रभाषणमपि प्रचलति। बीपीएल आपूर्तिपत्रानुसारं शर्करमूल्यं वर्धापयित्वा केरलस्थ राज्यसर्वकारः झटित्या 1 किलो परिमितं 6 रूप्यकाणां वर्धना सञ्जाता। मूल्यवर्धापनमपि वर्षपञ्चके वारद्वयं प्रवृत्तम्। एतत्सम्बन्धी भक्ष्यविभागस्य घोषणा जनमाध्यमाय। आलपुळ प्रतिप्रत्यायितस्य पदपरिवर्तनं प्रवृत्तं। न्यायाधीशः यु प्रतिभा एमएलए जनप्रतिनिधेः पुत्रं लहरीवस्तुसान्निध्ये न्यायबन्धनं कृतात् पश्चात् प्रतिप्रत्यायितस्य पदनिवर्तनाय मासपञ्चकं केवलम् अवशिष्टं भवति अधुना। वार्ताः विस्तरेण। श्रीनारायण गुरुदेवः सनातनधर्मवक्ता नास्ति इति मुख्यमन्त्री पिणराई विजयन्। गुरोः आचरणं वर्णव्यवस्थां विरुध्य कृतं युद्धमासीत् इति च मुख्यमन्त्री। किन्तु मुख्यमन्त्रिणः विवादपरामर्शे समानवेदिकायामेव प्रत्युत्तरं दत्तवान् वेल्लापल्ली। शिवगिरितीर्थाटनस्य उद्घाटनवेदिकायामासीत् वेल्लापल्ली नडेशस्य प्रत्युत्तरः। सनातनधर्मानुसारम् एकैक अणुमध्ये अपि ईश्वरसान्निध्यं भवति। तत्त्वमसि इत्येव अस्माकं वेदवाणी इति च वेल्लापल्ली प्रत्युत्तरमदात्। देहल्यां यदि प्रशासन अनुवर्तनं भवेत् तर्हि मन्दिरस्य तथा गुरुद्वारस्य च पुरोहितेभ्यः धनसाहाय्यं करिष्यति इति आम् आद्मी घोषणां विरुध्य प्रतिषेधः। गत 10 वर्षेभ्यः हैन्दवसमाजमाक्षिप्त केज्रीवाल एव अधुना एवं वदति। तस्य प्रस्तावः मतदानलक्ष्यं वहति इति च आक्षेपः। देहलीस्थ बालिकावाडी अध्यापिकायै अपि समयानुसृतं वेतनं नास्ति अधुना इति भाजपा आरोपयति। विस्तृतवार्तांशान् प्रति।
दहल्याम् आम आदमी दलस्य भरणानुवर्तनं प्राप्यते तर्हि क्षेत्रेषु तथा गुरुद्वारासु च विद्यमानेभ्यः प्रतिमासम् 18,000 दातुं पूजारी ग्रन्थिसम्मान योजनायाः प्रख्यापनं कृत्वा अरविन्द केजरीवाल विषयमिदं विरुध्य पद्धतेः पञ्जीकरणस्य आरम्भं कृत्वा प्लेस्थानस्थ आञ्जनेयमन्दिरस्थ अर्चकाः प्रतिषेधं कृतवन्तः। निर्वाचनस्य समये पण्डित सिख समूहानां सम्मतिदानं प्राप्तुं विद्यमानप्रक्रमः भवति आम आदमी दलस्य इति पुरोहिताः असूचयन्। गत 10 वर्षं यावत् हिन्दुविरुद्ध प्रक्रमं स्वीकृत्य आम आदमी सर्वकारः इमां स्थाने विद्यमानेभ्यः प्रतिमासं सहायं दत्तम् आसीत्। पूरा पॉलिटिकल है, करना था तो पहले करते, स्वागत करते हैं, होना चाहिए, पर पहले करना चाहिए था। 10 साल से आप खाली मुस्लिम लोगों को दे रहे थे, ये बात गलत है। निर्वाचनकाले सम्मतिदानं प्राप्तं विद्यमान केवलं घोषणम् अस्ति इति भाजपा दलं विमर्शनम् उन्नयत। अर्चकेभ्यः महिलेभ्यः तद्वत् वृद्धेभ्यः अपि धनसहायं केवलं प्रख्यापनं भवति इत्यपि विमर्शनमस्ति। दहली प्रदेशे गत सप्तमासेभ्यः बालिकावाड़ी उद्योगस्थेभ्यः वेतनमपि न दत्तमस्ति। अस्मिन् अवसरे आम आदमी सर्वकारस्य नूतन प्रख्यापनम् इदं लज्जाकरं भवति इति MP बांसुरी स्वराज अवोचत् कि आम आदमी पार्टी की दिल्ली सरकार ने पिछले 7 महीनों से आंगनवाड़ी वर्कर्स का जो वेतन है वो उनको नहीं दिया है। दूसरी तरफ आशा वर्कर्स मात्र 3,000 रुपया महीने की सैलरी पे काम कर रही है, उनका स्टाइपेंड नहीं बढ़ाया गया है और हर 3 साल पर उनका स्टाइपेंड बढ़ाना ये अनिवार्य था, ये लॉ में है, लेकिन आम आदमी पार्टी की सरकार ने ऐसा कुछ नहीं करा है। निर्वाचन अवसरे जनेभ्यः सौजन्यं धनसहायं च वाग्दानं कृत्वा सम्मतिदानं स्वीकर्तुं प्रयत्नं करोति आम आदमी इति विमर्शनम् उन्नीय कांग्रेस दलम् अपि निर्वाचनरङ्गे प्रविष्टमस्ति। वार्तादलं जनम् तीव्रपरिचरण विभागे चिकित्सायां वर्त उमा तोमस जनप्रतिनिधेः स्वास्थ्यकार्ये प्रगतिः प्रचलति। श्वासकोशे प्रवृत्तक्षतमासीत् समस्या हेतुः इतः परमपि वेण्टिलेटर् मध्ये अनुवर्तनीयं। समये एव आपत्सम्बन्धिवेदिकायाः सुरक्षा अपचयः व्यक्तं करोति परिशोधना। चलनचित्रकलाकाराणाम् उपरि प्रश्नकरणमपि सञ्जातं। सिजोयि वर्गीसं दिव्या उण्णीं च एतदनु प्रश्नं करिष्यतः। कण्णूर जनपदे हत्यापराधेः गृहप्रवेशकार्याय अतिथिवत् CPM नेतारः तथा CPM दलस्य दुर्वृत्ताः च। भाजपा कार्यकर्ता वडक्कुम्बाडि निखिलवध अपराधेः श्रीजितस्य गृहप्रवेशने एव मुख्य अतिथिवत् CPM नेतारः सन्निहिताः आसन्। गृहप्रवेशनकार्ये CPM कण्णूर जनपद कार्यदर्शी MP MV जयराजन् P जयराजन् PP दिव्या च समागताः। TP वधस्य अपराधी मोहम्मद शाफी, शुहैब वधे अपराधकः आकाश तिल्लंगेरी च सन्निहिताः आसन्। कार्यक्रमे TP केस् अपराधी कोडिसुनेः कृते परोल् अनुदितकार्ये अनुकूलतां प्रकट्य P जयराजन् प्रस्तावमपि कृतमासीत्। तिरुवनन्तपुरस्थ करकुलस्थ PA असीस् कलालयस्य अन्तः भस्मीकृत मृतदेहः। कलालयस्वामिनः देहं वा इति सन्देहः। नूतनतया निर्मितनिवासरचनायामासीत् मृतदेहः। आतङ्कतां विरुध्य समयानुसृतं स्वीकृत न्यायनिदेशाः आसीन् जम्मू काश्मीरे शान्तिस्थापनायाः पृष्ठो इति केन्द्र आभ्यन्तरमन्त्रालयं। सर्वकारीयनिदेशाय जनसमितिः अधिका एव। अवलोकनसमितेः प्रत्यावेदनपत्रं सूचयति यत् तत्रत्य आतङ्ककार्यं प्रतिरोधुं त्वरितरीत्या राष्ट्रीय आतङ्कविरुद्ध न्यायादेशमपि स्वीकरिष्यति इति। विशदांशान् प्रति ഭീകരവാദം വിരുദ്ധ്യ പ്രക്രമം സ്വീകൃത മോദി സർവകാരാः രാജ്യസുരക്ഷാं ദൃഢീകരോതി इति अस्य वर्षस्य अवलोकनवृत्तान्ते केन्द्रमन्त्रालयं व्यक्तम् अकरोत्। किञ्चिदपि आतङ्कवादं न भविष्यति इति अवस्थां लक्ष्यं करोति भारतम्। एतं निमित्तं नूतनभीकरविरुद्धनयं रूपीकरिष्यति। सामान्यजनानां सुरक्षायाम् आशङ्कयुक्ता प्रवर्तनं क्रियमाना नवसङ्घटनानां निरोधनम् अस्मिन् वर्षे अभवत्। आतङ्कवादीनाम् उपरि अतितीव्रप्रयत्नस्य विजयं भवति जम्मूकाश्मीरस्थ जनानाम् अधुना प्राप्ता समाधानं। निर्वाचने प्रवृत्ता आधिक्यं विषयम् इदं व्यक्तं करोति इत्यपि आभ्यन्तरमन्त्रालयं सूचयति। केषुचित् प्रदेशेषु विद्यमानमावोयिस्ट् आतङ्कवादाः तस्य अन्त्यश्वास अवस्थायां वर्तते। रहस्यान्वेषण विभागं शक्तं कृत्वा उत्तमा सुरक्षा प्रक्रमं कर्तुं साध्यम् अभवत्। तेन सह विविधानां भीकरविरुद्ध संस्थानाम् आयोगाः
नूतनसाङ्केतिकविद्याः उपयोगः च सुरक्षाप्रक्रमाणां संरक्षणाय प्राप्तम् अभवत् इति आभ्यन्तरमन्त्रालयं व्यक्तम् अकरोत्। वार्तादलं जनम्। वार्ता संस्कृतमत्र सम्पद्यते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् tv.com सन्दृश्यतां। शुभं भूयात्।